जातवेदसे सुनवामसो मम राति यतो निदहाति वेदः। स नः पर्षदति दुर्गानि विश्वानावेव सिन्धुं दुरितात् यज्ञिः। ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः। पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनयाय शंयोः। विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानो स्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सदस्तात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात् यज्ञिः। प्रत्नोषि कमीढ्यो अध्वरेषु सना च होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम। नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।